ॐ श्री गणेशाय नमः। अथ श्री आदित्य हृदय स्तोत्रम् विनियोगः। ॐ अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य अगस्त ऋषिः अनुष्टुप् छन्दः। श्री आदित्य हृदय भूतो भगवान् ब्रह्मा देवता। ओम बीजां रश्मिमते रीति शक्तिः। ओम तत्सवितुरित्यादि गायत्री कीलकम् निरस्ताशेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपगम्य ब्रवीत् रामगस्तो भगवास्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयस्यसि। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यं अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिंता शोक प्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम् पूजयस्व विशस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको हेषा तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनुधः कालो यमः सोमो ह्यमां पतिः पितरो वशवो साध्या यशनो मरुतो मनुः वायुर्वह्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्ण सदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्त सप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुः त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋषियजुः सामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथि प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कपिर्विश्वो महातेजा रक्तः सर्वभूतभवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तभो निघ्नाय रुचे लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः
एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदाश कर्तवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्विनमैकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं तं वधिष्यसि एवमुक्त्वा ततो गस्तु जगाम च यथा गतम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामास सुप्रीतो राघवः प्रयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिरिराचं शुचिर्भूता धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतो भवत् अथ रविर्वद निरीक्ष रामं मुदितमना परमं प्रिहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थिताम् रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थिताम् दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपगम्य ब्रवीत् रामगस्तो भगवास्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यं अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम् पूजयस्व विशस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनुरः कालो यमः सोमो ह्यमां पतिः पितरो वशवो साध्या यशनो मरुतो मनुः वायुर्वह्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुः त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋक्यजुः सामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कपिर्विश्वो महातेजा रक्तः सर्वभूतभवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नवग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे
भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तभो निघ्नाय रुचे लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदाशकर्तवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्विनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं तं वधिष्यसि एवमुक्त्वा ततो व्यस्तो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामास सुप्रीतो राघवः प्रयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिरिराच्यं शुचिर्भूता धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतो भवत् अथ रविर्वद निरीक्ष रामं मुदितमनः परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपगम्याब्रवीत् रामगस्तो भगवास्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यं अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम् पूजयस्व विश्वस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको हेषा तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनुरः कालो यमः सोमो ह्यमां पतिः पितरो वशवो साध्या यशनो मरुतो मनुः वायुर्वह्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋषियजुः सामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कपिर्विश्वो महातेजा रक्तः सर्वभूतभवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः
तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हरश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नवग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तभो निघ्नाय रुचे लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्विनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं तं वधिष्यसि एवमुक्त्वा ततो गस्तु जगाम च यथा गतम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामास सुप्रीतो राघवः प्रेयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिरिराच्यं शुचिर्भूता धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतो भवत् अथ रविर्वद निरीक्षरामं मुदितमना परमं प्रियस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्य ब्रवीद्रामगस्तो भगवास्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यं अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम् पूजयस्व विशस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको हेषा तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनुधः कालो यमः सोमो ह्यमां पतिः पितरो वशवो साध्या यशनो मरुतो मनुः वायुर्वह्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्
त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋषियजुः सामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथि प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कपिर्विश्वो महातेजा रक्तः सर्वभूतभवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नवग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तभो निघ्नाय रुचे लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्विनमैकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं तं वधिष्यसि एवमुक्त्वा ततो व्यस्तो जगाम च यथा गतम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामास सुप्रीतो राघवः प्रयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिरिराच्यं शुचिर्भूता धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतो भवात् अथ रविर्वद निरीक्षरामं मुदितमनः परमं प्रिहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थिताम् रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थिताम् दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्य ब्रवीद्रामगस्तो भगवास्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यं अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम् पूजयस्व विशस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः
एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनुधः कालो यमः सोमो ह्यमां पतिः पितरो वशवो साध्या यशनो मरुतो मनुः वायुर्वह्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुः त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋक्यजुः सामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कपिर्विश्वो महातेजा रक्तः सर्वभूतभवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नवग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तभो निघ्नाय रुचे लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदाशकर्तवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्विनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं तं वधिष्यसि एवमुक्त्वा ततो गस्तु जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामास सुप्रीतो राघवः प्रयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिरिराच्यं शुचिर्भूता धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविर्वद निरीक्ष रामं मुदितमनः परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितम् रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतस्य समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीत् रामगस्तो भगवास्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्स समरे विजयस्यसि
आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यं अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम् पूजयस्व विशस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको हेषा तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनुधः कालो यमः सोमो ह्यमां पतिः पितरो वशवो साध्या यशनो मरुतो मनुः वायुर्वहनी प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋषियजुः सामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कपिर्विश्वो महातेजा रक्तः सर्वभूतभवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नवग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तभो निघ्नाय रुचे लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयान् पुरुषः कश्चित् नावसीदति राघव पूजयस्विनमैकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं तं वधिष्यसि एवमुक्त्वा ततो गस्तु जगाम च यथा गतम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामास सुप्रीतो राघवः प्रेयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिरिराच्यं शुचिर्भूता धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतो भवात् अथ रविर्वद
निरीक्ष रामं मुदितमना परमं प्रियश्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितां रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्य ब्रवीद्रामगस्तो भगवास्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यं अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम् पूजयस्व विश्वस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको हेषा तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनुधः कालो यमः सोमो ह्यमां पतिः पितरो वशवो साध्या यशनो मरुतो मनुः वायुर्वहनी प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुः त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋषियजुः सामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कपिर्विश्वो महातेजा रक्तः सर्वभूतभवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नवग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तभो निघ्नाय रुचे लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्विनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं तं वधिष्यसि
एवमुक्त्वा ततो व्यस्तु जगाम च यथा गतम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामास सुप्रीतो राघवः प्रयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिरिराच्यं शुचिर्भूता धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतो भवत् अथ रविर्वद निरीक्ष रामं मुदितमनः परमं प्रहस्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्य गतो वचस्त्वरेति।